Om Jai Sri Mahagam Ganapatiye Namaha. Om Namo Jai Sri Rama. Today we will try to hear the slokas from Lord Sri Rama Pattabhishekam from 11 to 15 and learn them. These slokas are very effective. The text of these slokas are given in the description below. यावदावर्तते चक्रं यावती च वसुन्धरा तावत्त्वमिह सर्वस्य स्वामित्वमनुवर्तया भरतस्य वचः श्रुत्वा रामः परपुरञ्जयः तथेति प्रतिजग्राह निशसादासने शुभे तदशत्रुघ्नवचना निपुणाः श्मश्रुवर्धकाः सुखहस्ता सुशीघ्राश्च राघवं पर्युपासत पूर्वं तु भरते स्नाते लक्ष्मणे च महाबले सुग्रीवे वानरेन्द्रे च राक्षसेन्द्रे विभीषणे विशोधितजटः स्नातश्चित्रमाल्यानुलेपनः महार्णवसनो राम स्तस्तौ तत्र श्रिया ज्वलन् ॐ नमो जय श्रीराम